శ్రీస్మృతి పురాణానాం ఆలయం కరుణాలయం నమామి భగవత్పాద శంకరం లోకశంకరం. అపార కరుణాసింధుం జ్ఞానదం శాంతరూపిణం శ్రీచంద్రశేఖర గురుం ప్రణమామి ముదాన్వహం. ृदयतातिथिम् आस्मिन् हव्यायो होतन सुसामिद्धाय शोचिषे घृतं तीव्रं जो होतन अग्नये जातवे एदसे रन्त्वा आसमिद्धिरङ्गिरो घृतेन वर्धयामसि बृहच्छोचाय विष्ठ्या उपत्वाग्ने हविष्मादीर्घृताचीर्यन्तु हर्यता जुषस्वा समिधो मम भोर्भुवस्वर्द्योरिव भोम्ना भूमिरिव वरिम्ना तस्यास्ते पृथिवीदेवयजनि पृष्ठेऽग्निमन्नादमन्नाद्यायादाधे आयङ्गोः पृश्नेरक्रमे दसादन्मातरम् पुरः पितरम् च प्रयन्त् स्वाहा अन्तःशारदिरोचनास्य प्राणादापानदे यख्यन्महिषो दिवम् त्रिग्गाषद्धामविराजति वाक्पातङ्गाया धीयते प्रतिवस्तोरहद्युभिः अग्निज्योतिषन्द्वा वायुमतीम् प्राणवातीम् स्वर्गाज्ञस्वर्गायोपादधामिभास्वातीम् अग्निर्ज्योतिर्ज्योतिरग्निस्वाहा सूर्यज्योतिषन्द्वा वायुमतीम् प्राणवातीम् स्वर्गाज्ञस्वर्गायोपादधामिभास्वातीम् सूर्योज्योतिर्ज्योतिः सूर्यस्वाहा योर्देवेण सवित्रा सजोरात्रेन्द्रावत्या जुषाणो अग्निर्वेतु स्वाहा सजोर्देवेण सवित्रा सजोरुषसेन्द्रावत्या जुषाणः सूर्यो वेतु स्वाहा इह पुष्टिम् पुष्टिपतिर्दधात्विह प्रजागारामयतु प्रजापातिः अग्नये गृहपातये रयिमते पुष्टिपतये स्वाहा अग्नयेन्नादायान्नापतये स्वाहा ओ